दोषणजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानो भन्देभ्यो नमः प्रमञ्चधर्मनस्तमुभयोजान्योर्या याश्च ते हस्त इषभः पदाता भगवो वप अवदत्तधनुस्तगो सहस्राक्षसते सुधे निशर्यशल्यानामुखा शिवो नः शुभना भव विद्यन्धनः कपर्दिनो विशल्यो बाणव बुम्बुता अनेशन्नस्य शव आभुरस्य निसङ्गतिः या ते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज नमस्ते अश्वायुधाय नतताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यां परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो जयिषुनिस्तमाने अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरदकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय त्रिकाग्निकालाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनायै सङ्गमतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः अश्विन्यदाय पथीनां पतये नमो नमो वभुषाय नित्यानिनयनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय रताविने क्षेत्राणां पतये नमो नमः नमस्तु समश्रुताय हन्याय पदानां पतये नमो नमो रोहिताय स्थपतये भिक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो।